हरियों श्रीगुरु भिओनमहा भगवत कीता अष्टादशो ध्याया ह श्लोकम इर्वती यत्त आयुत्त प्राकृतस्तब्धा आयुत्त प्राकृतस शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च विषादीदीर्घसूत्री च कर्ता तामस उच्यते कर्ता तामस उच्यते अयुक् धठठो नैष्कृति कोलस आयुक्त प्राकृत षो नैष्कृतिकोलस विषादी दीर्घसूत्री कर्ता तामस उच्यते विषादी दीर्घसूत्री च कर्ता तामस उच्यते अयुक्तः प्राकृतस्तब्धः षठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते